शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं जयश्रीविष्णुप्रशान्त्या गजाननमहर्निशमनेकदन्तपद्माकमेकदन्तमुपास्महे गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मनगणैर्नविभूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मेदि विसेवितां पास्ये पङ्कजशङ्खपद्मनिभिर्युक्तं सदा शक्तिभिः सरसिजनयेन सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं। स्तोत्रं प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचां पद्मालयां पद्मां शुचिं स्वाहं स्वदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टा विभावरीम् अदिचिञ्चादितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलाकान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहां परां बुद्धिं अनगां हरिवल्लभाम् अशोकामृतं दीप्तं लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भावं पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनी पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिराम् इन्दुशीतलाम् आह्लादजननीं पुष्ट्यं शिवां शिवकरीं सतीं विमलां विश्वजननीं पुष्ट्यं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियां भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गं हरिणीं हेममालिनीं धनधान्यां करीं सिद्धिं श्रेण सौम्य शुभप्रदां नृपमेस्मागतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमस्थितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मी क्षीरसमुद्रास्तनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवनितं लोकैकदीपाङ्कुरं श्रीमन्मन्दकटाक्षलब्धविभवं ब्रह्मेन्द्रगङ्गाधरां त्रां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां माता नयामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमाता क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णं गोविन्दा गोविन्द।